हरि ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् हरि ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् हरि ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नानासुगन्ध पुष्पाणि निकाकालभवानि पुष्पाणि विहाणि सुषंकल सांगाय सपरिवाराय सायुधाय सतिकाय सवाहनाय शरणकमलस्य मंत्रपुष्पाञ्जलिं परिकल्पयामि ओम जय कीर्तानि चरणसिकाहतानि मन्यः तेहां सर्वोपनिषन्वानि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो प्रतिष्ठपदे पदे ओम सदाशासनं परिधेत्रे सप्तसमिदः प्रजावादेवाय प्रियन्तन्वाना अवदन स्वरूपं पशुं त्वमेव माता च पिता त्वमेव बन्धुः सखा त्वमेव तमेव नन्दौ तमेव दयिता नैन्द्रनाथा मच्छिन्द्रनाथा रजास्नाना करुणस्य समर्पयामि जय